हरि ओम्। ओं गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे नन्दे कुरु कुरुत्र गङ्गा प्रवासे पुष्करणे एतानि पुण्यतीर्थानि पितृतर्पणकाले विष्णोर्विष्णु अद्य पुण्यानि भाद्रमासे शुक्लपक्षे चतुर्दश्यां तिथौ मङ्गलवासरे शतभिषा मकरराशौ स्थिते श्रीचन्द्रमासि कन्याराशौ स्थिते श्रीभास्करे पुण्य नर्मदा दक्षिणतटे रायगांव ग्रामे मम ज्येष्ठमातुल जगन्नाथ प्रेतस्य सप्तमदिवसे यथा जमदण्ड जातनाथः मुक्तिर्भवेत् तथा मम पितृपुरुषाणां तथा वैकुण्ठनिवासः भवेत् इत्यर्थे पितृतर्पणं करिष्ये। पितृशान्त्यर्थे पितॄणां प्रीत्यर्थे पितृतर्पणं कार्य। गौतम गोत्र दुर्गा प्रसाद मिश्रोऽहं पितृतर्पणं करिष्ये। एवं शुभमस्तु शुभमस्तु। हरि ओम्। गौतम गोत्र अस्मत् पिता कलास्कन्दकरसं जलं सदा। गौतम गोत्र अस्मत् पिता कलास्कन्दकरसं जलं सदा। गौतम गोत्र अस्मत् पिता कैलासचन्द्रकर जलं सदा। गौतम गोत्र अस्मत् पितामह श्रीकरकर जलं सदा। गौतम गोत्र अस्मत् पितामह श्रीकरकर जलं सदा। गौतम गोत्र अस्मत् पितामह श्रीकरकर जलं। गौतम गोत्र प्रपितामह जयकर जलं। गौतम गोत्र प्रपितामह जयकर जलं सदा। गौतम गोत्र प्रपितामह जयकर जलं सदा। गौतम गोत्र अस्मत् पितामही महालक्ष्मी जलं सदा। ओम गौतम गोत्र अस्मत् पितामही महालक्ष्मी जलं सदा। गौतम गोत्र अस्मत् पितामही महालक्ष्मी देवी जलं सदा। गौतम गोत्र अस्मत् पितामही सरस्वती जलं सदा। गौतम गोत्र अस्मत् प्रपितामही सरस्वती जलं सदा। गौतम गोत्र अस्मत् प्रपितामही सरस्वती जलं सदा। गौतम गोत्र अस्मत् जन्मित पितामह जन्मदातृरूपेण पितामह गोपीनाथ जलं सदा। गौतम गोत्र अस्मत् जन्मदात्री स्वरूपिणी पितामही चंद्रमणि देवी जलं सदा। गौतम गोत्र अस्मत् कनिष्ठ पितामह वासुदेव देव जलं सदा। ओम गौतम गोत्र अस्मत् कनिष्ठ मातामही रेखादेवी जलं सदा। ओम गौतम गोत्र अस्मत् ज्येष्ठ पिता विघ्नेश्वर देव करसन्मणि जलं सदा। गौतम गोत्र अस्मत् ज्येष्ठ माता रासदेवी जलं सदा। ओम भरद्वाज गोत्र अस्मत् मातामह भरतकर देव सम जलं सदा। भरद्वाज गोत्र अस्मत् मातामह भरत देव सन्मणि जलं सदा। भरद्वाज गोत्र अस्मत् मातामह भरत देव सन्मणि जलं सदा। भरद्वाज गोत्र अस्मत् प्रमातामह वैद्यनाथ देव जलं सदा। भरद्वाज गोत्र प्रमातामह वैद्यनाथ देव जलं सदा। भरद्वाज गोत्र प्रमातामह वैद्यनाथ देव जलं। भरद्वाज गोत्र वृद्ध प्रमातामह वनमाळी देव जलं। भरद्वाज वृद्ध प्रमातामह वनमाळी देव जलं। भरद्वाज वृद्ध प्रमातामह वनमाळी देव जलं। भरद्वाज गोत्र अस्मत् मातामही सुनादेवी जलं सदा। भरद्वाज गोत्र मातामही सुनादेवी जलं सदा। भरद्वाज गोत्र मातामही सुनादेवी जलं सदा। भरद्वाज गोत्र अस्मत् प्रमातामही सुवर्णदेवी जलं सदा। भरद्वाज गोत्र प्रमातामही सुवर्णदेवी जलं सदा। भरद्वाज गोत्र प्रमातामही सुनादेवी जलं सुवर्णदेवी जलं सदा। भरद्वाज गोत्र वृद्ध प्रमातामही मुक्तादेवी जलं सदा। भरद्वाज वृद्ध प्रमातामही मुक्तादेवी जलं सदा। भरद्वाज गोत्र वृद्ध प्रमातामही मुक्तादेवी जलं सदा। ओम भरद्वाज गोत्र अस्मत् कनिष्ठ मातामह भीमसेन श्रीकृष्ण देव जलं सदा। भरद्वाज कनिष्ठ मातामही पद्मावती जलं सदा। भरद्वाज कनिष्ठ मातामह भीमसेन देव जलं सदा। वरदकनिष्ठमातामही कुन्तीदेवी जलं सदा वरदकनिष्ठमातामह अर्जुन देव देव शर्मा सदा वरदकनिष्ठमातामही उषाराणी देवी जलं सदा वरदकनिष्ठमातामह मधुसूदन देव समुद्रं सदा वरदकनिष्ठमातामही वासन् जलं सदा वरदकनिष्ठमातामह त्रिलोचन देव समणि जलं सदा वरदरुद्रकनिष्ठमातामही चञ्चला देवी जलं सदा भरदपुत्र अस्मत् जन्मदातृरूपेण प्रमातामह श्रीगणेश देव वरदरुद्र जन्मदातृस्वरूपिणी प्रमातामही श्रीमद्देवी जलं सदा वरदपुत्र अस्मत् जन्मदातृस्वरूपेण वृद्धप्रमातामह राधा चरणदेव समुद्रं सदा वरदपुत्र जन्मदातृस्वरूपिणी वृद्धप्रमातामही वैदेवी जलं सदा। ॐ वरदपुत्र अस्मत् मातुल रजनीकान्त देव समुद्रं सदा वरदपुत्र मातुल हृषिकेश देव समुद्रं सदा। ॐ भरदपुत्र अस्मात् ज्येष्ठमातुला जगन्नाथ प्रेतशान्त्यर्थे जलं स्वधा। हरि ओं। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुषेभ्यो जलं स्वधा। सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे सन्तु सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभावितं। श्रीलक्ष्मीनृसिंहार्पणमस्तु। सर्वपितॄणां शान्तिर्भवतु। सर्वे वैकुण्ठगामिनं भवन्तु। सर्वे वैकुण्ठगामिनः भवन्तु। ततो सूर्यार्घ्यम्। ॐ नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मनारायण विरञ्चनारायण शङ्करात्मने नमो नमः। ॐ नमः सूर्याय नमो नमः। ॐ नमः सूर्याय नमो नमः। सर्वे आरोग्यिणः सन्तु। कोऽपि दुःख पीडया पीडितो न भवतु। सर्वेषां मङ्गलं भवतु। सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभावितं। श्रीलक्ष्मीनृसिंहार्पणमस्तु। यत् मया कृतं तस्मै लक्ष्मीनृसिंहार्पणमस्तु। ॐ नमो नर्मदबुधेश्वराय नमो नमः। ॐ नमो नर्मदबुधेश्वराय नमो नमः। ॐ नमो नर्मदबुधेश्वराय नमो नमः। ॐ ग्रम्यमहाविष्णुरभातामघं नृसिंहं विषाणभद्रमुदुर्मामि। ॐ सप्तमुखं नृसिंहानश सप्तमुख्य महालक्ष्मी नमस्ते। ॐ श्रीलक्ष्मीनृसिंहार्पणमस्तु। ॐ श्रीनारायण नमस्ते।